नेक्स्ट राऊंडला गेलेले विद्यार्थ्यांची नावं पुढीलप्रमाणे आहेत. माधवी शरद देशपांडे, खाडे विश्वाई श्रीमंत, प्रभांजन प्रदीप नाकरे, दिव्या सिद्धेश्वर गाडगे, समृद्धी शीतलकुमार हेरवाडे, कोमल सूरज भारती, वृषाली राजाराम नल्लवडे आणि विजय अनिल माने या विद्यार्थ्यांचं नेक्स्ट राऊंडसाठी कॉंग्रॅच्युलेशन फॉर सिलेक्शन ऑफ द नेक्स्ट राऊंड. बॅच बी मध्ये आपल्याकडे प्राची रणवरे, सायली पाटील, ज्योती कुंभार, राजनंदिनी राठोड, सर्वेश आदमाने, अक्षता बामणे, अनामिका शिकवण आणि तृप्ती काटकर यांचं सिलेक्शन झालेलं आहे. सेकंड फेरीसाठी त्यांचं अभिनंदन. त्यांनी पुढे यायचं आहे, त्यांना जजेस प्रश्न विचारतील आणि मग थर्ड राऊंडसाठी सिलेक्शन होईल. तर पहिली विद्यार्थिनी आहे माधवी शरद देशपांडे. सहा मिनिटाचा वेळ आहे. 6 मिनिटाचा टाइमर करावा. 6 मिनिटाचा टायमर सेट कर. कोण आहे तिथं कोण तुम्हाला अँकरिंग आहे का? नित्याहिता आहार नाही येत तर पुढचं सांगतो. नाही पुढचा श्लोक विचारतो. विकारो धातु वैषम्यं साम्यं प्रकृति उच्यते सुखसज्ञकम् आरोग्यं विकारो दुःखमेवच. द्विविध उपक्रमणीय अध्याय. यतिरहित बहि दोषान् शोधनं च तत्पंचतः विरोगमनं कायशी दरेको हस्तविस्फुरिः. अजीर्णं भेषजं वारी. अजीर्णे दीच जवारी जीर्णे वारी फलप्रदं भोजने चामृतं वारी भोजनान्ते सप्तनम्. भेषज क्षपिते. भेषज क्षपिते पथ्यम् आहारो गृहणं क्रमात्. भेषज क्षपिते पथ्यम् आहारो गृहणं क्रमात्. आदित्यं नमस्कार. आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जन्मान्तरस्य हस्तेषु दारिद्र्यनोपजायते. नैर्मल्यं. नैर्मल्यं भावशुद्धिश्च विना स्नानं न युज्यते तस्मात् कार्यविशुद्धत्वस्नानमात्रे विधीयते. गुरूणाम् अर्थं सौहित्यं. गुरुणामर्धसौहित्यं लघुनाम्नातिपृक्तता मात्राप्रमाणं निर्दिष्टं सुखं यावत् विजीर्यते. शाली षष्टिको वधू. शालिषष्टिकगोधूम मुग्धमांसयवारी. पाचने दीपने. पाचने दीपने स्नेहेतान् स्वेतेषु परिष्कृतान् शोधे शोधने काले यथा सन्न यथा वनं. सर्विचारा. दोषा कदाचित. दोषा कदाचित कुप्यन्ति चित्ता लंघनपाचने येतु संशोधनेषु ज्ञानं तेषां पुनरुद्भवः. दक्षतीर्थ. दक्षतीर्थार्थशास्त्रार्थो दुष्टकर्मासु चेतुष बहुकल्पं बहुगुणं सम्पन्नं योग्यमौषधम्. नैर्मल्यं नैर्मल्यं भावशुद्धिश्च विना स्नानं न युज्यते तस्मात् कार्यविशुद्धत्व स्नानमात्रे विधीयते. चय एव. चय एव. दोषादि विज्ञानी आहे म्हणला. चय एव स्वधाम्यैव प्रवेशो वृद्धिहेतुषु.
देशकालात्मक. त्यागा प्रज्ञापराधा. नाही. निदाने माधवा. निदाने माधव श्रेष्ठ सूत्रस्थाने तू अभ्यता शारीरिक सुश्रुत श्रेष्ठ चरक वस्तू चिकित्सके पक्वाशय कटी. पक्वाशय कधी सक्ती श्रोतास्ति स्पर्शनेन्द्रियं स्थानं वातस्य तत्रापि पक्वात्मानं विशेषतः प्रीणनम. प्रीणनं जीवनं लेपो स्नेहो धारणपूरणे गर्भोत्पादश्च धातूनां श्रेष्ठा कर्मक्रमात्मस्मृतम् उष्मणा. उष्मणोऽल्पबलत्वेन धातुमाद्यमपाचितं दुष्टमामाशयगतरसम् आमं च चक्षे सर्वदेह. सर्वदेहो प्रविस्मृतान् सामान् दोषान् न निर्हरे दीनान् धातुष्वनुक्लिष्टान् फलाकामातरसानिव अत्यंबु. शिशिराद्य. शिशिरादि त्रिभीतैः मुक्तायनमुत्तरमादानं च तथा आदत्तेन्दुना प्रतिदिनं बलम् पाचने दीपन. पाचने दीपने स्नेहितान् स्वेते च परिष्कृतान् शोधये शोधने काले यथा सन्न यथा बलम् ओजस. ओजस्तु तेजो धातूनां सूत्रान्तानां परं स्मृतं हृदयस्थमपि व्यापि देहस्थितिनिबन्धनं स्निग्धसोमात्मकं शुद्धम् ईशत् लोहितपीतकं यत्नाशे नियतं नाशो यस्मिन् तिष्ठति तिष्ठति निष्पन्दन्ते यतो भावा विविधा देहसंशय प्राणायामेन. प्राणायामेन युक्तेन सर्वरोगक्षयो भवेत् अयुक्ताभ्यासयोगेन सर्वरोगस्य संभवम् चय एव. गुरुणामार्ध साहित्य. गुरुणामर्धसौहितं लघुनाम्नातिपृक्तता मात्राप्रमाणं निर्दिष्टं सूक्ष्मं यावत् विजीर्यते अनुरक्तः. अनुरक्तः. अनुरक्तशुचिर्दक्ष बुद्धिमान् परिचारकः आढरोगी भीषकवशो ज्ञापकः सर्ववाणिकी ओजस्तु. ओजस्तु तेजो धातूनां सूत्रान्तानां पदं स्मृतं हृदयस्थमपि व्यापि देहस्थितिनिबन्धनं लीनान् धातुष. लीनान् धातुषनुक्लिष्टान् फलाकामातरसानिनः आश्रयस्ते नाशायते सुदुर्निर्हरत्वतः देशचक्षपिते. देशचक्षपिते पथ्यम् आहारो गृहणं क्रमान्तः शालिषष्टिक गोधूम मुग्ध मांसघृतादिः अथर्वविहिता. नाही प्रयोगः. प्रयोगशमयितव्याधिनेकं यो अन्नमुदीरयेत् न सो विशुद्धशुद्धं तु शमयेत् यो न पोपयेत् क्वचित् धर्मः. क्वचित् धर्म क्वचित् मैत्री क्वचित् अर्थ क्वचित् यश धर्माभ्यास क्वचित् चेति चिकित्सा नास्ति निष्फलम् नित्यं हिताहार. अत्यंबुमान. यदीर्येद्बहिर्दोषान् पञ्चधा शोधनं जगत् विरोहो भवनं काय शिरोरेको अस्त्रविस्तृतिः नैर्मल्यं भावशुद्धिश्च स्थानं विना न युज्यते तस्मात् कार्यविशुद्धर्थ स्थानमादौ विधीयते अजीर्णे वेषजं वारि जीर्णे वारि फलप्रदं भोजनच्चमृतं वारि भोजनान्ते विषप्रदम् व्यायामात् उष्मनत्पैष्ण्यात् हिताचरणादपि कोटशाखास्ति मर्माणि धृतत्वान्मारुतस्य च दोषा कदाचित् कुप्तन्ति जीता लङ्घनपाचनैः ये तु संशोधने शुद्धां न तेषां पुनरुद्भवः
सर्वदेह विस्तृतान सामान दोषान निर्हरेत् दीनान धातुष्वल क्लिष्टान फलद्दा माद्रसानिव आश्रयस्य हि नाशाय ते सिद्धो निर्हरत्वतः श्लोक complete करा. आश्रयस्य नाशाय. आश्रयस्य हि नाशाय ते सिद्धो निर्हरत्वतः. जय एव. च एव जयतोषपूपितं प्रविरोधनं सर्वकोपे बलीयांसं शेषदोषविरोधतः. ओजक्षयाचे श्लोक सांगा. ओजक्षीयते कोपक्षुध्यानक्षोकक्षमादिभिः बिभेति दुर्बलो तीक्ष्णं ध्यायति गतिकेन्द्रियं दुच्छायो दुर्मना युक्तो दुःखं भवेत् कामक्षतक्षये. प्रयोगः शमये व्याधि. प्रयोगः शमयेत् व्याधिम् एकं यौन्यम् उदीरयेत्. शमयेत् व्याधिम् एकं यौन्यम् उदीरयेत् नास विशुद्धं शुद्धस्तु शमयत्यो न कोपयेत्. व्यायामात् उष्मनस्तैक्ष्ण्यात् अहिताचरणादपि कोष्ठशाकास्य धर्माणि धृतत्वा नारुतस्य च. देशकालात्मविज्ञानं सवृत्तस्य अनुवर्तनम् अथर्वविहिता शान्ति प्रतिकूलं ग्रहार्चनम् अनुत्पत्ते समासेन विधिरेष प्रदर्शित. मासेर्पि संख्ये माघाले क्रमात् षड्ऋत स्मृत शिशिरोत वसन्तश्च ग्रीष्म वर्षा शरद्हिमा शिशिराद्य त्रिभस्तैस्तु विद्याभयेन उत्तरम् आदानं च तत् आदत्तेन्द्रुणां प्रतिदिनं बलम्. अन्ये दोषेभ्य एवाति दुष्टेभ्यो अनन्यमूर्छनात् कोद्रयभ्यो विषयस्येव वदन्तामस्य उद्भवम्. प्रियं जीवनं निर्भो सिंहो धारणं पूरणे गर्भोत्पादस्तु धातूनां श्रेष्ठकर्मक्रमात् स्मृतम्. श्लेष्मास्थिरत्व स्निग्धत्व क्षमादिभिः सन्धिबन्ध क्षमादिभिः. आदित्यस्य नमस्कारेण ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते. हिताहितं सुखं दुःखम् आयुस्तस्य हिताहितं मानं च तस्य यत्रोक्तम् आयुर्वेदस्य उच्यते. शरीरजानां दोषाणां क्रमेण परमोषणं दस्तिविवेकगमनं तथा तैलं घृतं मधु. वेगानधारणेद्वात विमुद्रक्षवटुटक्षुरा निग्रहाकाशश्वमश्वास गृहाशुक्षर्भिरेतसा. देशकालात्मविज्ञानं सकृत्यस्यानुवर्तनम् अथर्वगीता शान्ति प्रतिकूलग्रहाच भूताद्यस्पर्शनोपायो निर्दिष्टश्च पृथक् पृथक् अनुत्पत्ते समासेन विधिरेष प्रदर्शित.
नित्यमिताहार विहारसेवी नित्यमिताहार विहारसेवी समुक्षकारी विषयश्वसक्त दाता समसत्परक्षण क्षमावानोक्त सेविच्च भवत्य रोगा. विकारो धातु वैषम्यम विकारो धातु वैषम्यं साम्यं प्रकृतिरुच्यते सुखसौज्ञकम् आरोग्यं विकारं दुःखनिवेदनम् आजीर्णे भेषजं वारी अजीर्णे भेषजं वारि जीर्णे वारि बलप्रदं भोजने चामृतं वारि भोजनान्ते विषप्रदम् दक्ष दक्षतीर्थार्थशास्त्रार्थो वृत्तकर्माशु चरित्रः बहुकल्पं बहुगुणं सम्पन्नं योजनौषधम् अनुरक्तोषिते तत्सबुद्धिमान् चर्चारता गुरुणार्थ गुरूणाम् अर्धसौविध्यं लघूनां नातिपुत्रता मात्राप्रमाणं निर्दिष्टं सुखं यावत् विजीयते पक्वाशे पक्वाशयकटिसक्ति स्वप्रासित्वशनिन्द्यं स्थानं वा तस्य तत्रापि पक्वाधानं विशेषतः चयैव चय एव जय दोषां कुपितं तु विरोधयं सर्वकोपे बलीयां संशेषदोषाविरोधः पाचने पाचने दीपनस्नेहस्तां स्वेदेशपरिष्कृतां दीनानाद अत्यंगोपाल अत्यम्बुपाना च विपच्यतेन निराम्बुपाना च स एव दोषा तस्मात् नरोवह्निविवर्धनाय मुहुर्मुहुर्वारि विवेक भूरि प्राणायामेन प्राणायामेन योगेन सर्वरोगक्षय भवेत् अयुक्ताभ्यासयोगेन सर्वरोगस्य सम्भवम् जीवनीय जीने औषधी जीवनी औषधम जीवनी औषधक्षीररसादा तत्र भेषजम् ओजोरुभविदेयस्य पुष्टिपुष्टिपदोदयम् प्रीणनम प्रीणनं जीवनं देहो स्नेहो धारणपुरणे गर्भोत्पादच धातूनां श्रेष्ठकर्मक्रमात्मकम् नैर्मल्यम नैर्मल्यं भावशुद्धिश्च विना स्नानं न विद्यते तस्मात् कार्यविशुद्धर्थं स्नानमादौ विधीयते येतिरे निर्दोषाण यदि निर्दोषां पञ्चदाशोधनं चलत् निरूहो वमनं कार्यशिरो विपुत्रविस्मृतिः नित्यम नित्यं हिताहारविहारसेवी समीक्षकारी विषयस्वभक्त दाता समसत्यपरं क्षमावान् आप्तोपसेवी च भवत्यरोगः वेगान्य वेगानधारयद्वादमिमुद्रक्षुभदुक्षुधां निद्राकासंश्रमश्वासं भाषितशर्दिरेतसां शिश्राद्य शिशिराध्यासिरिष्टेषु विद्यालयमुत्तरम् आदानं च ददागत्ते नृणां प्रतिदिनं बलम् रागादिरोगान् रागादिरोगान् तदां शक्तान् विशेषकाय प्रसुरान् शेषान् औत्सुक्यमोहारतिदाञ्जखानयो पूर्वविद्याय नमोस्तस्मै दोषायान्ति दोषायान्ति तथा तेभ्यस्त्रोतो मुखविशोधनात् दोषायान्ति तथा तेभ्यस्त्रोतो मुखविशोधनात् वृद्ध्याभिषन्दनात्पाकात् कोष्ठं वायोश्च निग्रहात् आश्रयस्य आश्रयस्य हि नाशाय ते स्त्रीदुर्निर्हरत्वतः क्वचित् धर्मा क्वचित् धर्मा क्वचित् मैत्री क्वचित् अर्थ क्वचित् यथा कर्माभ्यास क्वचित् चेति चिकित्सानास्ति निष्फला अजीर्णे अजीर्णे भेषजं वारि जीर्णे वारि बलप्रदं भोजने चामृतं वारि भोजनान्ते विषप्रदम् त्यागः त्यागप्रज्ञापराधानाम् इन्द्रियोपशमस्मृति देशकालात्मविज्ञानसंवृत्तस्यानुवर्तनम् दोषाः दोषाः कदाचित् कुप्यन्ति विकारलङ्घनपाचिने ये तु संशोधनेषु भानतेषां पुनरुद्भवः अड्यो आढ्यो रोगीभिः शर्वशो ज्ञापकस्तत्त्ववानपि शरीरजानां दोषाणां क्रमेण परमौषधं बस्तिर्विरर्को वर्णं तथा तैलं घृतं मधुः पुरकण्ठ पुरस्कण्ठशिरक्लोम पर्वाण्यामाशयोरसा मेदो घ्राणं च जिह्वा च कपस्य सुतरामुरः निष्पद्यन्ते यतोभावा विविधादय संश्रया निष्पद्यन्ते यतोभावा विविधादय संश्रया आदित्यस्य नमस्कारान् कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते भेषजक्षपिते
भेषजक्षतिदेपथ्यमाहारे गृहणे तमाशारिषष्टिकगोधूममुद्गमासकृतादिभिः रोगः सर्वेपि रोगा सर्वेपि जायन्ते वेगो दीर्घधारणे निर्दिष्टं साधनं तत्र भूयिष्ठं वेदतां प्रति मासे द्विसंख्ये मासे द्विसंख्यैर्मार्गाद्ये क्रमात् षटुत्वा स्मृता शिशिरोत्सवसन्तश्च ग्रीष्मवर्षाशरद्धिमा बस्तिरिरको बस्तिर्वेर्को वमनं तथा तैलं कृतं वधू विधेर्यात्मादि विज्ञानं मनोरौषधं परम् त्यागः त्यागप्रज्ञापदाधानानिन्द्रियोपशमः निजागन्तुक निजागन्तु विकाराणाम् उत्पन्नानां च शान्तो निजागन्तु विकाराणाम् उत्पन्नानां च शान्तो दोषायन्ति तथा दोषायान्ति तथा तेभ्यः स्रोतो मुखविशोधनात् वृद्ध्याभिषन्दनात् पाकान् कोष्ठं वायुष्य निग्रहात् बिभेति विभेदी दुर्लभो विष्णध्यायति व्यथितेन्द्रियदुच्छाय दुर्मनादुःख भवेत् क्षामशिकक्षय चित्रविदायु हितायितं सुखं दुःखम् आयुस्तस्य हितायितं मानसिकस्य यत्रत्वम् आयुर्वरस उच्यते निदाने विधाने माधवश्रेष्ठ सूत्रस्थाने तु वाक्पद शारीरे सुशितस्य श्रेष्ठ चरतस्तु चिकित्सते व्यायाम दुश्मन व्यायामादुष्मासे ज्ञातहिता चरणादपि व्यायामादुष्मासे ज्ञातहिता चरणादपि कोष्ठाशाखासि मर्माणि उतन् वाङ्मार्गस्य च कोष्ठा औषधातु मतामूलं सदा देहस्य चञ्चला उत्साह उच्छ्वास निश्वास चेष्टा वेगप्रवर्तनं प्रत्ययाच्या धातूनां पक्वाशय पक्वाशयकटी सती श्रोत्रास्ति स्पर्शनेन्द्रियं स्थानवाचते तत्रापि पक्वाधानं विशेषतः चय एव चय एव चैव जय दोषं कुपितं तु अविरोधयन् सर्वकोपेवलियान् संशेषदोषाविरोधयन् उष्मनो उष्मनोऽल्पबलत्वेन धातुमाध्यमोपाचितं दुष्टमामाशयगतं रसमामं प्रचक्षते नाभिरामाशय नाभिरामाशयस्वेदोलसितारुभिरन्तस्य दुःखस्पर्शनं च पित्तस्य नाभिरत्र विशेषतः क्वचित् धर्म क्वचित् धर्म क्वचित् मैत्री क्वचित् अर्थ क्वचित् यशः कर्माभ्यासः क्वचित् चेति चिकित्सा नास्ति निष्फला विविधोपक्रम्याद्य यदि यद् बहिर्दोषान् पञ्चधा शोधनं च यत् निरोवमनं कायशिरोरिक्वस्त्रविस्तृतिः अजीर्णभेषज अजीर्णभेषजं वारी जिह्मे वारी बलप्रदं भोजने चामृतं वारी भोजनान्ते विषप्रदम् आदितस्य आदित्यस्य नमस्कारान् कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते रागादिरोगान् सततानुशक्ता न शेषताय प्रसुता न शेषान् औत्सुक्यमो अरतिदान् जघान्यो पूर्ववैद्याय नमोऽस्तु तस्मै ऋतुचर्याध्याय मासे द्विसंख्ये माघाद्ये क्रमात् षडऋतुभः स्मृता शिशिरोक्तवसन्तश्च ग्रीष्मवर्षाशरद्युमः शिशिराद्यास्त्रिभिस्तैस्तु विद्याध्ययनमुत्तरम् आदानं च तदा आरक्ते नूनां प्रतिदिनं बलं दोषा कदाचित् कुप्यन्ति जिता लङ्घनपाचने येतु संशोधने शुद्धां न तेषां पुनरुद्भवः नित्यं हिताहारविहारसेवी समीक्षकारी विषयशोसक्तः दाता समासक्तपरक्षमावान् आप्तोपसेवी च भवति अरोगः भेषजशपिते पथ्यम् आहारही गृहणं क्रमात् षष्टिकगोधूममुद्गमांसभृतादिः विकारो धातु वैशनं साम्यं प्रकृति उच्यते सुखसंज्ञकम् आरोग्यं विकारो दुःखमेव वा प्रीणनं जीवनं देवो स्नेहो धारणपूरणे गर्भोत्पाद च धातूनां श्रेष्ठकर्मक्रमात् स्मृतम् निष्पद्यन्ते यतो भवा विविधा देहसंशयः ओजक्षीयत कोपशुद्धानुशोकश्रमादिभिः व्यायामात् अपेक्षणात् अहिताचरणात् अपि कोष्ठाशाखासि मर्माणि भूतत्वात् मारुतस्य च सर्वदेहप्रवृत्तान् सामान् दोषान् निरहयत् वीणां धातुषनुत्क्लिष्टान् फलात् अमात्रसान्यो वा आश्रयस्ते इति नाशाय तेस्यो निरहत्वतः पाचनेदीपने शोधयितान् स्वेदश्च परिष्कृतान् शोधने काले यथा सन्नं यथा बलम् निदाने माधवः श्रेष्ठः सूत्रस्थाने तु वाग्भटः शारीरे सुजितः श्रेष्ठः चरमस्तु चिकित्सते अजीर्णभेषजं वारी जिह्मे वारी बलप्रदं भोजने चामृतं वारी भोजनान्ते विषप्रदम् नैर्मल्यं भावशुद्धिश्च विना स्नानं न युज्यते तस्मात् कार्यविशुद्ध्यर्थं स्नानमादौ विधीयते अत्यम्बुपानाच्च विभज्यतान्नं निरम्बुपानाच्च स एव दोष तस्मात् नरोवनि विवर्धनाय मुर्मुर्वारी तु वेत्पुरी
उरकंठशी रकलो मग परवानी आमाशय रस मेदोग्रानांच्या जीवाच्या कफस्य सुतराम उर सामयिकत्व सामायिकत्व दिशांत येच्या रोगास्तुद्भव आमेनतेन संपृक्त दोषा दुष्टाच्या दूषितः समगत्या सम्यग्गत्याच्या धातूनां अक्षराणां पाठरेणुच जीवनी औषध जीवनी औषध क्षीर रसातस्तत्र भेषजम् ओजवृद्ध विदेहस्य पुष्टिबलोदयः शरीरजानां शरीरजानां दोषाणां क्रमेण परमौषधं बस्तिर्विरेको वहनं तथा तैलं घृतं मधु दक्षतीर्थ दक्षस्तीर्थात् शास्त्रात् दृष्टकर्माशु चिर्विशः बहुकल्पं बहुगुणं सम्पन्नं योग्यमौषधम् गुरूणां गुरुनामर्धसौविध्यं लघुनां नातिदुर्गता मात्राप्रमाणं निर्दिष्टं सुखं यावत् विजीर्यति नित्यं हितार नित्यं हिताहार विहारसेवी समीक्षकारी विषयशोऽसक्तः दाता समसक्तपरक्षमावान् आप्तोपसेवी च भवति अरोगः रोगा सर्वेपि रोगाः सर्वेऽपि जायन्ते वेगो दीर्घनधारणे निर्दिष्टं साधनं तत्र भूयिष्ठं हेतुतान् प्रति दोषशेषस्य दोषशेषस्य पाकार्थम् अग्ने संदुक्षणाय च दोषशेषस्य पाकार्थम् अग्ने संदुक्षणाय च जीर्णाशनितो भेषजम् इन्द्रास्तब्धगुरुतरे दोषोत्क्रमे अध्याय यदि यद्वैर्दोषान् पंचधा शोधनं च निरोवमनं कायशुरविपवस्त्रविशूरि क्षयवजयदोषं कुपितं तु हृदयान् सर्वगोप्यबल्यान् संशेषदोषविरोधताम् आयुष्कामी अध्याय रागादिरोगान् सततानुशक्तानां शेषकाय प्रसुतानशेषानां सुख्यमोहारतिगाञ्जगान् यो पूर्ववैद्याय नमोऽस्तु तस्मै शरीरजानां दोषानां क्रमेण परमौषधम् बस्तिर्विवेको वहनं तथा तैलं घृतं मधु धीधैर्यात्मादिज्ञानं मनोदोषौषधं परं विषद्रव्याणि उपस्थाता रोगी पादचतुष्टयं चिकित्सितस्य निर्दिष्टं प्रत्येकं तच्चतुर्गुणं वेगानं रोगाः सर्वेऽपि जायन्ते वेगो दीर्घनधारणे निर्दिष्टं साधनं तत्र भूयिष्ठं हेतुतान् प्रति वेगानाधारे वातविमुत्रशवद्रुढशुधां निद्राकाशश्वासजङ्गाश्रुचर्विरेकसाम् त्याग प्रज्ञापराध त्यागः प्रज्ञापराधश्च इन्द्रियोपशमः स्मृतिः देशकालात्मविज्ञानं सर्वतस्य अनुवर्तनम् अथर्ववीता अशान्तिः भवति तु अपतर्पणात् भूताद्यस्पर्शनोपायो निर्दिष्टश्च पृथक् पृथक् अनुत्पत्तेसमासेन विधि एष प्रदर्शितः निजगन्तुविकाराणाम् उत्पन्नानां च शान्तये ओजाक्षीत ओजः क्षीयेत कोपशुद्धानशोकशमाभिः दोषभेदी अध्याय पक्वाशयपटी सखी श्रोत्रास्ति स्पर्शनेन्द्रियं स्थानं वातस्य तत्रापि पक्वा दहनं विशेषतः नाभिरामाशयस्य दोलसिका विदुरं रसः दोष धातू सदा बुद्धस्य पंचम उत्साहोच्छ्वास चेष्टावर्तने पक्वाशय पक्वाशयपटी सखी श्रोत्रास्ति स्पर्शनेन्द्रियं स्थानं पातस्य तत्रापि पक्वादानं विशेषतः उरकण्ठशिरक्लोम चय एव जले दोषं कुपितं विरोधयन् सर्वकोपे बलीयान् संशेषदोष विरोधतः व्यायामाकुष्मणस्तैक्ष्णा अहिताचरणादपि उष्मणो अल्पबलत्वेन आमेन तेन संपृक्ता दोषा दृश्याश्च दूषिताः लीनान् धातुषु लीनान् धातुष्वनुक्लिष्टान् फलात्मात्रसायव आश्रयस्य तु नाशाय ते स्युर्निर्हरत्वतः पाचनैः दीपने पाचनैर्दीपनैः स्वेदैश्च परिष्कृता शोधने काले यथा सन्नं यथा बलम् हिताहितं हिताहितं सुखं दुःखम् आयुस्तस्य हिताहितं मानं च तच्च यत्रोक्तम् आयुर्वेदः स उच्यते यदीरयत् यतीरये बहिर्दोषान् पञ्चधा शोधनं च तत्
निरुहो वमनपाय शिरोरेकोस्त्र विस्तृती प्रीणनम प्रीणनं जीवनं लेपो स्नेहो धारणपूरणे गर्भोत्पादश्च धातूनां श्रेष्ठं कर्मक्रमात्स्मृतम् ओजस्तु ओजस्तु तेजो धातूनां शुक्रान्तानां परं स्मृतम् हृदयस्थमपि व्यापी देहस्थितिनिबन्धनम् ओजः क्षीयते निष्पद्यते यतो निष्पद्यते यतो भावात् नाभिरामाशय नाभिरामाशयः स्वेदो लसिकारुधिरं रसः दृक्स्पर्शनं च पित्तस्य नाभिरत्र विशेषतः व्यायामात् व्यायामात् उष्णस्तैक्ष्णात् अहिताचरणादपि प्रयोगः शमये प्रयोगः शमये व्याधिं जीवनीय औषध जीवनीय औषध क्षीररसाद्यास्तत्र भेषज गुरुणां वर्धन गुरुणामर्धसौहित्यं लघूनाम्नातितृप्तता मात्राप्रमाणं निर्दिष्टं सुखं यावद्विजीर्यति गर्भोत्पादश्च गर्भोत्पादश्च धातूनां श्रेष्ठं कर्मक्रमास्मृतम् सम्यग्गता सम्यग्गताश्च धातूनाम् अक्षाणां पाठवेन च हृदय अनुग्रहणाद्यविकृतः पित्तं पङ्क्तिष्मदर्शने शुत्रुट शत्रुरुचिप्रभामेधा धीशौर्यतनुमार्गरुहि नित्य आहार नित्यमिताहार विहारसेवी समीक्षकारी विषयेष्वसत्त्व दाता समं सत्यपर क्षमावा आप्तोपसेवी च भवत्यरोगः त्यागः प्रज्ञापरः त्यागः प्रज्ञापराधानाम् इन्द्रियोपशमः स्मृतिः देशकालात्मा विज्ञानं संवृत्तस्य निवर्तनम् अन्ये दोषेभ्य एवापि दुष्टेभ्यो अन्योन्यमूर्च्छनात् शान्तिम् आम शान्ति आमविकाराणां भवति त्वपतर्पणात् त्रिविधं त्रिविधे दोषे तत्समीक्षा प्रयोजने शिशिरान्ते शिशिराभ्यास्त्रिभिस्तैस्तु विद्यादयनमुत्तरम् आदानं च तदा दत्ते गुणां प्रतिदिनं बलम् ये तु ये तु संशोधने शुद्धां न तेषां पुनरुद्भवः भेषजशपिते भेषजक्षपिते पथ्यम् आहार गृहणक्रमात् शाली षष्टिकगोधूम मुद्गमांसघृतादिः अत्यम्बुपानान्न अत्यम्बुपानान्न विपच्यते अन्नं निरम्बुपानात् न स एव दोषः तस्मान्नरो वह्निविवर्धनाय मुहुर्मुहुर्वा पिबेद भूरि रागादिरोगा रागादिरोगान् सततानुषक्तान् अशेषकार्यप्रसृतानुशेषम् औत्सुक्यमोहारतिदाञ्जगानो यो पूर्ववैद्याय नमोऽस्तु तस्मै ओजस्तु ओजस्तु तेजो धातूनां शुक्रान्तानां परस्मृतं सम्यक् हृदयस्थमपि व्यापी देहस्थितिनिबन्धनम् वेगान्नधारयत्वात् शिशिरादि दक्षतीर्थ बुद्धिमान परिचय बीजक्रम्याणि
विषद्रव्यानकस्तथा रोगी पातदृष्टि तस्य दृष्टिकं प्रत्येकं तस्य गुणं दोषाः कदाचित् दोषा कदाचित् कुप्यन्ति सीतालग्न पाचन केतु संशोधने पुनः न तेषां पुनरुद्भवः गुरुणाम् अर्धसं गुरूणाम् अर्धसौहित्यं लघूनां नक्षत्रतः मात्रा प्रमाणं निर्दिष्टं सुखं यावत् विजिति नित्यं हिताहार नित्य हिताहार विहार सेवी संक्षकारि दाता समसत्य परश्रम गुणात्मक सेविच भवत्यवः शरीरजानां शरीरजानां दोषाणां क्रमेण परमोषधं भक्ति विरेकोमनं तथैव निर्गमनं त्यागः प्रज्ञापरा त्याग प्रज्ञापराधानानि वियोपश्मस्मृति देशकालात्म विज्ञान सदुक्तस्यानुवर्तनम् अतर्व विहिता शांति प्रतिकूल अर्शनम वृत्ताद्य स्पर्शन उपाय निर्दिष्टस्य पृथक् अनुपत्य समासेन विदिरेश प्रदेशते निजगतो विकरण प्राण संगे गुरुणां मध्ये सौहित्यं लघूनां प्रतिपिक्तः मात्रा प्रमाणं निर्दिष्टं सुखं यावत् विजिते दोष धातु मदन बुधि सदा देश कमशलः उत्साह उच्छ्वास विश्वास चेष्टा वेग प्रवर्तन समकत्तेच धातु नामांसनाचा पाठविण्याचे नाभिरामाशयः नाभिरामाशय षड्रसिका विरसः ऋतुस्पर्शनं च चित्तस्य नाभिस्तस्य विशेषतः प्रयोगः शमये प्रयोगसमये व्याधिम् एकम् अन्यम् उदिरते प्रयोगसमये व्याधिम् एकम् अन्यम् उदिरते न हि शुद्ध देहस्थ क्वचित् धर्मः क्वचित् धर्म क्वचित् मैत्री क्वचित् अर्थ क्वचित् देशः कर्णाभ्यास क्वचित् चिकित्सा नास्ति निष्फलः प्राणायामेन प्राणायामेन युक्तेन सर्वरोगक्षयोभयेन युक्त अभ्यासयोगेन सर्वरोगस्य सम्भवः उष्मणो अल्पबल उष्मणो अल्पबलेन तेन धातुमाद्यम् अपाचितं दुष्टम् अमाश्रयेतं रसम् अपाचितं ओजः क्षीयत् ओजशीयते कोपशुका ध्यान शोध समाधिभिः विभेति दुर्बल विश्रम ध्यायति विधि इंद्रियं दुच्छाय दुर्बल विश्रम शामसतस्य ओजशीय दोष भेदीयमधला म्हणजे रोज भेद यद दीर्घेत बाह्य दोषणा पंचदान शोधनम सुरत निरोधे वमनम काय शिरोरोगी अस्त्रिति चय एव चयेव जयेत सर्व चयेव जयेत दोषे चयेव जयेत दोषे कुपिले को विरोधे सर्व कुपिले बलियां शेष दोष विरोधः रागादि रोगा रागादि रोगान सततान तत्कान शेषकाय प्रस्थान शेषान औत्सुक्य मूलंति दर्जगणयो पूर्वय जाई नमस्तस्मै भेषज क्षपिते देशजा सपिते पत्ते आहारे गृहणे क्रमात् षष्ठी शादी षष्ठी गौरी मुग्ध मांस भूतादिति अथर्व विहिता अथर्व विहिता शांति प्रतिकूल अर्शन भूताद्य स्पर्शन उपाय निर्दिष्टस्य पृथक् पृथक् जीर्णाशने तु वैशे निर्नाशने तु भैसज्यं निन्द्यास्तब्ध गुरुद्वे दोषशेषत पाकार्थम् अग्निसंरक्षणाय च अत्यम्बुपानानां विपेचक अन्नं निरम्बुपानस्यैव दोषः तस्मात् नरो वह्निवर्धनाय मुहुर्मुहुर् वारिपिपित भूमि निदाने माधवः निदाने माधव श्रेष्ठ सूत्रस्थाने तु वाग्भटः शारीरे सुश्रुतश्रेष्ठ तर्कस्तु चिकित्सते सर्वदेह प्रविष्टता सर्वदेह परिसुतान् सामान दोषान् विना धातु अनुदृष्टान् सामान दोषान् विरहितः बिभेति दुर्बलो अभिषेक विभेति दुर्बल विश्रम ध्यायति विभेति निर्दिष्टाय दुर्बल दोष शामस्तस्य दोष दोष धातु मला दोष धातु मला मूलं सदा द्वैत तमचलः उत्साह उच्छ्वास विश्वास शेष वेग प्रवर्तनः तमगत्तेच धातु नामाक्षरं पाठरेण व्यायामात् उष्मणात् व्यायाम उष्णात् तीक्ष्णात् दिनिचरणादपि कोष्ठ शाखाते मर्माणि गुप्तत्वात् मारुतस्य च प्राणायामेन प्राणायामेन युक्तेन सर्वरोगक्षयो भवेत् अयुक्त अभ्यास योगेन सर्वरोगस्य सम्भवः आदित्यस्य आदित्यस्य नमस्कारं ये कुर्वन्ति दिने जन्मान्तरसहस्रेण दारिद्र्यं नोपजायन्ते अतएव काल मृत्युहरणं सर्वव्याधिविनाशनं सूर्य उपादकं तीर्थं जाटने धारयेत् सदा अन्ये दोषेभ्यः अन्य देशेभ्यः एव दुष्टेभ्यः अरण्यवृक्षणात् कोद्रव्यविषस्य वदन्ति आमस्य सम्भवः जीवनीय औषधम् जीवनीयम् औषधं शीलरसाद्य तत्र भेषजम् ओजोवृद्धिः देहस्य तुष्टिपुष्टिप्रयोगः वेगान् न धारयेत् वेगान् धारयेत् वात वीरमुत्र शवकृतसुधां निद्राकाशश्रमस्वाद जृम्बा अस्मत्सर्वितसां गुरूणाम् अर्धसौहित्यं लघूनां नक्षत्रतः मात्रा प्रमाणं निर्दिष्टं सुखं यावत् विजिते शरीरजानां दोषाणां शरीरजानां दोषाणां क्रमेण परमोषधं भक्तिविवेकोगुणं तथा तैलं रूपं गुरु
यदिरे बहिर्दोषा यद् बाह्य दोषना पंचराशोधनं निरुहे वमनं काय शिरोति अस्ति कोष्ठात् शाखास्ति मर्मणि कोष्ठ शाखास्ति मर्माणि ऋतत्वात् मारुतस्य च तत्र अष्टच विलम्बन्ति कोष्ठ शाखास्ति मर्माणि ऋतत्वात् मारुतस्य च दोषा यदि तथा तेभ्यः स्वतः विधनं शाखा उत्तम वनं कोष्ठ यांची वाईचं निघालं आमेन तेन संपृक्ता आमेन तेन संपृक्ता दोष दुष्य दूषित सामा इति उपदिश्यन्ति ये च रोगदुद्भवः प्रीणनं जीवनं तीर्णं जीवन व्यप स्नेह धारण पूर्ण गर्भोत्पादश धातु नमस्म श्रेष्ठ कर्म क्रमात्मक थँक्यू अजीबने द्विविध उपक्रमणीय उरुकंठ आदित्यस्य आदित्यस्य नमस्काराणि कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते प्रीणनं प्रीणनं जीवनल्लेपः स्नेहो धारणपूरणे गर्भोत्पादश धातूनां श्रेष्ठं कर्मक्रमास्मृतं चयेव चयैव जयद्दोषं कुपितं त्वविरोधे सर्वकोपे बलीन्यासं शेषदोषाविरोधतः आमेन तेन आमेन तेन सम्पृक्ता दोषा दूषाश्च दूषिताः सामा इत्युपदिश्यन्ते ये च रोगास्तदुद्भवाः व्यायामादूष्म व्यायामादूष्मणस्तेक्षादहिताचरणादपि कोष्ठाच्छाकास्ति मर्माणि विगतवान् मारुतस्य च अत्यङ्गुपानां अत्यङ्गुपानां न विपच्यतेऽन्नं निरङ्गुपानां च स एव दोषः तस्मान्न रोगहनिविवर्धनाय मुहुर्मुहुर्वाणि पिबेत धूरि जीवनी औषध जीवनीयौषधक्षीररसद्यस्तत्र भेषजम् ओजो वृद्धो देहस्य पुष्टिपुष्टिबलोदयः आश्रयश्री नाशाय आश्रयस्य हि नाशायते सुर्दुर्निर्भरत्वतः पाचनैर्दीपनस्नेहे सांस्वेदेश परिष्कृतान् शोधयच्छोधने काले यथा सन्नं यथा बलम् नाभिरामाशय नाभिरामाशयस्वेदो लसीकारुतिरम्रसः दृक्स्पर्शने च पित्तस्य नाभिरत्र विशेषतः सम्यगत्या सम्यग्गत्या च धातूनां श्रेष्ठं अक्षाणां पाटलेन च अनुगृह्णन्यपि विकृत पित्तं पक्ष्यूष्णदर्शनैः दोषायन्ति दोषायान्ति तथा तेभ्यः स्रोतो मुखविशोधनात् वृद्ध्याभिष्टन्नात्पाकात् कोष्ठं वायोक्षनिग्रहात् प्रयोगः प्रयोगः शमयत्याभिन्नैकं योनिमुदीरे नासौ शुद्धस्तु शमयत्यो न कोपयेत् नैर्मल्यं नैर्मल्यं भावशुद्धिस्तु विना स्नानं न युज्यते तस्मात् कार्यं शुद्धर्थ स्नानमादौ विधीयते आश्रयस्य आश्रयस्य नाशायते सुर्दुर्निहरत्वतः पाचनैर्दीपनस्नेहे सांस्वेदैश्च परिष्कृतान् शोधयच्छोधने काले यथा सन्नं यथा बलम् प्राणायामेन प्राणायामेन युक्तेन सर्वरोगक्षयो भवेत् अयुक्ताभ्यासयोगेन सर्वरोगस्य सम्भवः नित्यं नित्यं हिताहारविहारसेवी समीक्षकारी विषयेष्वसक्तः दाता समः सत्यपरोक्षमावानाप्तोपसेवी च भवत्यरोगः ऋतुचर्याध्याय मासे द्विसंख्यर्माघाते ग्रहाषड्ऋतवस्मृतः शिशिरोपवसन्तश्च ग्रीष्मो वर्षाशरधिमाः शिशिराद्यास्तुभिस्तस्तु विद्यां गणनमुत्तरम् आदाने च तदागत्ते ढोणां प्रतिदिनं बलम् बस्त्रिविरेको शरीरजाणां दोषाणां क्रमेण परमौषधं बस्तिर्विरेको वमनं तथा तैलं घृतं मधु रागादिरोगां रागादिरोगान् सततानुशक्तान् अशेषताय प्रसृतान् शेषान् औत्सुक्यमोहारतिकान् च घान यो पूर्ववैद्याय नमोऽस्तु तस्मै दोषशेषस्य दोषशेषस्य पाकार्थम् अग्ने सन्दुक्षणाय च शान्तिरामविकाराणां भवति प्रभुतर्पणात् उष्मनो ऊष्मणोऽल्पबलत्वेन धातुमाध्यमपाचितं दुष्टमामार्गेण तं रसमामप्रचक्षते क्वचित् धर्मः क्वचित् धर्म क्वचित् मैत्री क्वचित् अर्थ क्वचित् यशः कर्माभ्यास क्वचित् चेति चिकित्सा नास्ति निष्फला जीवनी औषध जीवनीयौषधक्षीररसाद्यास्तत्र भेषजम् ओजो वृद्धो हि देहस्य तुष्टिपुष्टिबलोदयः दोषभेदी अध्याय पक्वाशयकटी सक्ति श्रोत्रास्ति स्पर्शनेन्द्रियं स्थानो वा तस्य तत्रापि पक्वाधानं विशेषतः नाभिरामाशयस्वेदो लसीकारुतिरम्रसः दृक्स्पर्शने च पित्तस्य नाभिरत्र विशेषतः पुरः कण्ठशिरोक्लोम परमाण्यामाशयोरसः
मेघोहानेच जिह्वाच तपस्य सुतरामुरः व्यायामादुष्ण व्यायामादूष्मणस्ते छात हिताचरणादपि कोष्ठाच्छापास्ति कर्माणि कृतत्वान् मारुतस्य च आमेन तेन आमेन तेन सम्पृक्ता दोषा दुष्टाश्च दूषिताः सामा इत्युपदिश्यन्ते ये च रोगाः सदुद्भवाः दोषायन्ति दोषायान्ति तथातेभ्यः स्रोतो मुखविशोधनात् वृद्ध्याभिषण्णात् पाकात् कोष्ठात् वायोश्च निग्रहात् अन्ये दोषेभ्यः अन्ये दोषेभ्यो एवाति दुष्टेभ्यो न्यूनमूर्छनात् कोद्रव्येभ्यो विषस्येव वदन्त्यामस्य सम्भवम् बिभेति विभेति दुर्बलोभिः सन्ध्यायति गतितेन्द्रियः तुच्छायो दूर्मणारुक्षो भवेच्छामश्च तच्छये ओजोवृद्धो ओजोवृद्धो नेहस्य तुष्टिपुष्टिबलोदयः हिताहितं हिताहितं सुखं दुःखमायुस्तस्य हिताहितं माने च तच्च यत्रोक्तम् आयुर्वेदः स उच्यते अत्यम्बुपानम् अत्यम्बुपानान्न विपच्यते निरम्बुपानं च स एव दोष तस्मान्नरोगमणि विवर्धनाय मुहुर्मुहुर्वारि पिबेत धूरिः निष्पद्यन्ते निष्पद्यन्ते यतो भावा विविधादेव संशया ओलक्ष्येत कोपक्षुद्धान शोकसमाधिः विभेति दुर्बलोभिः सन्ध्यायति गतितेन्द्रियः सम्यग्गत्या सम्यक् गत्या च धातूनां वक्षाणां पाटवेन च अनुगृह्णयति विकृतः पित्तं पक्षूष्मदर्शनैः सुकृतुचिप्रभामेधाभिः शौर्यतनमार्दवैः सर्वदेह प्रविष्टता सर्वदेह प्रविष्टान् सामान् दोषान् न निर्हरेत् लीनान् धातुष्वनुत्युष्टान् फलादामाग्रसानिव विजय मानेश्वर. शरीराणां शरीराणां दोषाणां क्रमेण कर्मोषधं वस्तिविरेको वमनं तथा दैनन्दितं मधु दाता समा दातासमः सत्यपरः क्षमावान् आप्तोपसर्गे च भवत्य रोगः दोषा कदाचित दोषा कदाचित् इत्यन्ति जिता धर्मेण पाचन येषु संशोधने सुद्धा न तेषां पुनरुद्भवः वेगान्न दार वेगान्नधारे एवात विद्वत् रक्षवत् विक्षुदां निद्रापाश्रमश्वास शुभशुद्धविवेकसाम् अजीर्ण विशेषण अजीर्णेनेषु संवारी जीर्णे वारी वरप्रदं भोजने चामृतं वारी भोजनान्ते विषप्रदम् हिताहितं हिताहितं सुखं दुःखम् आयुस्तस्य हिताहितं मानं च तच्च यत्रोक्तम् आयुर्वेदं स उच्यते विकारो धातु विकारो धातु वैषम्यं साम्यं प्रकृतिरुच्यते सुखसौख्यम् आरोग्यं विकारो दुःखं च एव च एव चेदोषं कृतं प्रतिरोधयन् सर्वकृतेव विन्यासं शेषदोषाभिरोधकः उष्मणोऽल्प उष्मणोऽल्पवल्क्वेन धातुमाध्यमपाचनं दुष्टमामाशयरतं रसमामं प्रचक्षते दोषधातु दोषधातुमरामूलं सदा वेदस्य पञ्चरः उत्साहोच्च वास्निष्ठाश्चेष्टा वेदप्रवर्तने आश्रयस्य आश्रयस्य हि नाशाय तेषु दुर्गेह कृतः पाचनटिपणे स्नेहस्थान् स्वेदे च परिष्कृतान् कोद्रव्य कोद्रव्येभ्य गोत्रवेभ्यो विषस्यैव वदन्त्यामस्य सम्भवम् आमेन तेन सम्पृक्ता दोषा दुष्टश्च दूषिताः प्राणायामेन प्राणायामेन युक्तेन सर्वरोगक्षयो भवेत् अयुक्ताभ्यासयोगेन सर्वरोगस्य सम्भवः क्वचित् धर्म क्वचित् धर्म क्वचित् धर्म क्वचित् मैत्री क्वचित् अर्थः क्वचित् देशः कर्माभ्यास क्वचित् प्रीतिः चिकित्सा नास्ति निष्फला द्विवियोगक्रमी अध्याय यदि वेदविदोषान् पञ्चदाशोधनं चलति निरोहोवं दम्पाय शिरोरेकोऽस्त्रविस्तृतिः ऋतुचर्या मासेऽग्निसङ्ख्यं नागाद्यै क्रमात् चतुर्थः स्मृता शिशिरोत वसन्तश्च ग्रीष्मो वर्षाशरद्धिमा शिशिराद्यस्तु विस्तैतु विद्याधरणम् उत्तरम् आदानं च तदागत्ये नुनां प्रतिदिनं परम् भेषज क्षपितु वेषजक्षति देपथ्यम् आहारग्रहणक्रमात् शालिषष्टि गोधूम ऊर्ध्वमांसोद्धृतादिभिः रोगाः सर्वेपि रोगाः सर्वेपि जायन्ते वेगो जीवनधारणे निर्दिष्टं साधनं तत्र भूमि श्रम्यति कान्तति गुरूणां गुरुणामर्धसौलित्यं लघुनां नाति दुःखता मात्राप्रमाणं निर्दिष्टं सुखं यावति जीवति दोषभेदीय अध्याय पक्वाशे प्रतिसक्ति स्पर्शनेन्द्रियं स्थानं वातस्य तत्रापि पक्वाधानं विशेषः नाभिरामाशे यस्वेदो रसिकारुदिनं तस्य दुःस्पर्शनं च वित्तस्य नाभिरत्रविशेषः पुरःकण्ठशिरः पर्वाण्यामाशयो रसः वेदोघ्राणं च युवाच कपस्य सूत्रामुरः प्रीणनं जीवनं प्रीणनं जीवनं लेपः स्नेहो धारणपूर्णे
सर्वोत्पादश्च धातूनां श्रेष्ठं कर्मफलमस्मृतम् बिभेति विवेति दुर्बलवीक्षणं ध्यायेत् विवेति देव्यः दुरुच्छायो दुर्मनारुक्षो भवेच्छामश्च दक्षे क्षुतत्रोट चित्रोडिची प्रभामेधा ईशौर्यतनुमार्गवै श्लेष्मास्तिरत्वस्निग्धत्व सजीवन्दक्षमार्गी जीवनीय जीवनीयं च दक्षिररसाद्यस्तत्र भेषजम् ओजौद्धौ हि देहस्य दृष्टिपुष्टिबलोदयः निष्पंदत निष्पद्यते यतोभावा विविधादयः संशया ओजः क्षीयत् ओक्षुद्यान् शोक्षमादिभिः नैर्मल्यम नैवल्यं भावशुद्धिश्च विना स्नानं विद्यते तस्मात्कार्ये विशुद्ध्यर्थं स्नानमादौ विधीयते निदान इदानीमादौ श्रेष्ठ शुभ्रस्नाने तु आकृतः शारीरे शुष्कतः श्रेष्ठश्चरकस्तु चिकित्सिते त्यागः त्यागः प्रज्ञापराधानाम् इन्द्रियोपशमस्मृतिः देशकालत्मविज्ञानं सदवृत्तस्यानुवर्तनं नित्यं हिताः नित्यमिताः विहारसेवी समीक्षकारी विशेषसत्त्वः दाता समः सत्यपरक्षमावान् आप्तोपसेवी च भवत्यः वेगान वेगान्नधारे एवात प्रवचवत् उच्छुनां निद्राकाश समश्वास जोगास विचर्तिरेतसाम् अथर्वगीता अथर्वगीता शान्तिः प्रतिकूलग्रहार्चन भूताद्यस्पर्शनोपायो निर्दिष्टश्च पृथक् जीर्णाशने जीर्णाशने तु ऐषज्यं युजास्तब्धतु रुद्रे दोषशेषस्य पाकारकम् अग्नेः संदोक्षणाय च दोषोक्रमणीयाते च एव च यद्दोषं कुपितं प्रतिरोधे सर्वकोपे वरीयासं शेषदोषाभिरुद्धतः प्रयोगः शमयेद्व्याधिम् एकं गण्यमुदीरयेत् नासो विशुद्धः शुद्धस्तु शमयेद्यो न कोपये व्यायामादुष्मनस्तैक्ष्णादयिताचरणावत् कोष्ठाचाकासु नर्माणि पृथक्त्वान्मारुतस्य च दोषायान्ति तदातेभ्य स्वर्गो भक्तिशोधनात् बुद्ध्याभिसन्दनात् पाकात् कोष्ठं वायोश्च निर्गमात् पुष्पणोऽल्पबलत्वेन धातुमाद्यमुपाचितं दुष्टमामाशयगतं रसमामं प्रचक्षते ओजस्तु ओजस्तु तेजो धातूनां शुक्रान्तानां परस्मृतं हृदयस्थमपिव्यापी देहस्थितिबन्धनम् सम्यगत्या च धातूनाम् अक्षाणां पाठवेन च अनुगृह्णाते विकृतः चित्तं पक्ष्मदर्शनाय यदिरेत यदिरेत् बहिर्दोषान् पञ्चदाशोदनं च विरोहोवं नष्टाय शिरोरेतोऽस्त्रविस्मृतिः रागादिरोगान् सततानुशक्तान् शेषकायकसुतान् शेषान् औत्सुक्यमोहात् क्रीडान् जगान् पूर्ववैद्यायनं वस्तुतस्मै दक्षश्रीतार्थशास्त्रार्थो दुष्टकर्मासु चेतुष अनुरक्तः शुचिर्दक्षो बुद्धिमान् परिचारकः रोगानुत्पादनीयाते वेगान्नधारे यद्वात विमुद्र चवदुच्चिता निद्राकात् श्रमश्वास जिह्वा श्रुतति वेतसाम् सर्वेशात्मना वेगान्नधारे यद्वात विमुद्र चवदुच्चिता निद्राकात् श्वास जिह्वा श्रुतति वेतसाम् रोगा सर्वेपि जायन्ते वेगो धीरनधारणं शालिषष्ठी देशदक्षपीठेकप्रमाहारविभ्रमं प्रमाशालिषष्टिकगौतुमविद्वमासवृतादिभिः देशकालात्मविज्ञानं तद्रूपस्यानुवर्तनं मात्राशक्ती गुरुनामसौविध्यं लघूनाम्नातिकृप्तता मात्राप्रमाणं निर्दिष्टं सुखं यावत् विजिरेति अजीर्णे भेषजं जीर्णे बाधिफलप्रदं भोजने चामृतं वारि भोजनान्ते विषप्रदं दुष्टामाशय आम्ही उष्मनाल्पबलत्वेन धातुमाद्यमपाचितं दुष्टमामाशयस्वेदो विविध उपक्रमणी यतिर्यत् बहिर्दोषान् पञ्चदाशोधनं च निरोमनं काय शिरोरोग अस्त्रविस्मृतिः प्राणायामेन युक्तेन सर्वरोगक्षयो भवेत् अयुक्ताभ्यासयोगेन सर्वरोगस्य सम्भवः पाचनैः दीपनैः स्नेहैः स्वेदैस्तान् च परिष्कृतान् च एव यद्दोषं कुपितं त्वविरोधयन् न सर्वदोषे
जयेव जयतोषं कुपितं तो विरोधयं सर्वदोषबलीयां स शेषदोषविरोधकः शांती शान्त्यां विकाराणां भौतिको अपदर्पणात् त्रिविधे दोषे तत्समीक्ष्य प्रयोजयेत् नित्यहिताहार विहार से भी समीक्षकारी विशेष हो सकता है दाता सम सत्यपरः क्षमावान आपको सेवेचे भगवत्यरोगः शिशिरादेवी त्रिविधेस्तु विद्यातयनम् उत्तरम् आदानन्ते तत् आदन्ते गुणां प्रतिदिनं बलम् मासे हि विसन्धेहि माघाते हि क्रमात् दशऋतुवस्मृतः शिशिरोऽथवा सन्तश्च ग्रीष्मवर्षाशरदिमा अन्ये दोषोऽपि देवाति दुष्टेभ्यो अन्योन्यमूर्च्छनात् को द्रव्येभ्यः विशेषेव वदन्ति आमस्य सम्भवम् आमेन तेन सम्पृक्तां आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते नैर्मल्यभावशुद्धिश्च स्नानं जीवनी औषधौ क्षीररसात् तत्र भेषजम् ओजरूपविदेहस्य तुष्टिपुष्टिबलोदयः व्यायामात् उष्मनन्तैक्ष्णात् हिताचरणादपि कोष्ठादशाकास्ति मर्माणि कृतत्वान् मारुतस्य च ओजस्तु तेजधातूनां सुक्रान्तानां परं स्मृतम् हृदयस्थमपि व्यापि देहस्थितिनिबन्धनम् ओजक्षीयेत कोप शुद्धान् शोकश्रमादिभिः दुर्बलो अभीक्ष्णं ध्यायति विदितेन्द्रिये भूतादिस्पर्शनमुपायो निर्दिष्टश्च पृथक् अथर्वविहिता शान्ति ग्रहाणो प्रतिकूलग्रहार्चनं देशकालात्मविज्ञानं सदृक्तस्य अनुवर्तनम् शरीरजानां दोषानां क्रमेण परमौषधं बस्तीविरेको मनं तथा तैलं कृतं मधु निद्रा श्वासकोश वेगानधारयित वातावरणमुत्र शोधकक्षुधां निद्राकाशसमश्वासजृम्भाश्वच्छर्दिरेकसाम् अथर्वविहिता शान्ति ग्रहान् प्रतिकूलग्रहार्चनं भूतादिस्पर्शनम् उपायो निर्दिष्टश्च पृथक् भूतादिस्पर्शनम् उपायो निर्दिष्टश्च पृथक् अथर्वविहिता शान्ति प्रतिकूलग्रहार्चनं क्वचित् धर्म क्वचित् मैत्री क्वचित् अर्थ क्वचित् यश कर्माभ्यास क्वचित् चेति चिकित्सा नास्ति निष्फला उरकण्ठशिरक्लोम पर्वाणि आमाशयोरसः मेघव्राणस्य विवाह च गभस्य सुतरामुरः दोषायन्ति तथा स्मृतो मुखविशोधनात् वृद्धया विषण्डनात् पाकात् कोष्ठं वायुश्च निग्रहात् अन्यदोषभ्येवाति दुष्टेभ्यो अन्योन्यमूर्च्छनात् द्रव्येभ्यः विशेषेव वदन्ति आमस्य सम्भवम् शरीरजानां दोषाणां क्रमेण परमौषधं बस्तीविरेको मनं तथा तैलं कृतं वदतु जय एव जयतोषम् गर्भोत्पादश्च धातूनां श्रेष्ठं कर्म क्रमात् स्मृतम्
ओजस्सुतेषु धातूनां शुक्रान्तानां प्रकरं स्मृतं हृदयस्थमपीडापीडेव स्थितिः निबन्धते ओजक्षीये कोपक्षुदधान शोकशमाधि जीवनीय औषधक्षीररसाद्या तत्र विशेषम् ओजो वृद्धो हि देवस्य पुष्टिबलोदय वृद्धाभिषन्दनात् कोष्ठवायुष्य निग्रहात् आमेन अनेन दृष्टेन तदेव आदिश्य पूर्णते आश्रयश्रीनाशाय भवेत् क्षामश्च तदक्षि पाचने दीपने स्नेहे स्थाने सुहृदयश्च परिष्कृतानि हिताहितं सुखं हिताहितं मानं च तच्च यत्रोक्तम् आयुर्वेदस्य उच्यते क्वचित् धर्म क्वचित् मैत्री क्वचित् अर्थ क्वचित् यश कर्माभ्यास क्वचित् चेति चिकित्सा नास्ति निष्फला निदाने माधवस्य तु पुत्रस्थाने तु वार्पटौ शरीरे तु श्रुतश्रेष्ठचरकस्तु चिकित्सा प्राणायामेन युक्तेन रोगक्षयो भवेत् अयुक्त अभ्यासयोगेन सर्वरोगसम्भवः नैर्मल्यं भावशुद्धिश्च स्नानं विना न युज्यात् अजीर्णे देशजं वारी जीर्णे वारी बलप्रदं भोजने च अमृतं वारी भोजनान्ते विषप्रदम् शरीरजानां दोषाणां क्रमेण परमौषधं बस्तिविरेको गमनं तथा तैलं घृतं मनः आगन्तुविकाराणाम् उत्पन्नानां च शान्ते हितं हिताहारविहारसेवी समीक्षकारी प्रयोजनेत हितं हिताहारविहारसेवी समीक्षकारी विषयेषु आसक्तदासा समसत्यपर भवेत् क्षमावान् भवेत् क्षमावानश्च भवत्येव विकारो धातुवैषम्यं साम्यं प्रकृति उच्यते सुखसौन्यकम् आरोग्यं विकारो दुःखमोहः उष्मण अल्पबलस्तु अन्येभ्यो दोषे पक्वाशय कटुसक्ति श्रोत्रमस्ति स्पर्शनेन्द्रियं स्थानं वा तस्य तत्रापि तत्त्वाधानं विशेषः पीननं जीवनं लेपः स्नेहोदाहरणपूर्णे गर्भोत्पादश्च धातूनां श्रेष्ठं कर्म क्रमादसूर्यम् ओजक्षीये ते कोपक्षुदधानशोकश्रमादि दोषधातु मदानुदं सदा देवस्य चञ्चल उत्साह उच्चवास निश्वास निष्ठावैद प्रवर्तते रागादिरोगान् सततानुशक्तान् अशेषकाय प्रस्तुतान् शेषान् औचित्यमोहारहिताचकान् ये पूर्ववैद्याय नमोऽस्तु सन्ति मार्गादि प्रमादशततवस्मवाशिशिरोतवसन्तश्च भीष्मवर्षाशरति नित्यं हि आहारविहारसेवी समीक्षकारी विषयवासक्तदाता समसत्यपर क्षमावानार्थोपसेवी च भवत्येव
गुरुनाम अर्धसौवित्तं लघुनामन अतिपुस्तका मात्राप्रमाणं निर्दिष्टं सुखं यावतीचे अजीर्ण अजीर्णाशनी अजीर्णाशनी परिसंख्या अजीर्णाशने शांतिरामणी कारण शांती आमविकाराणां उत्पन्नानां च शान्ते प्राणायामेन युक्तेन सर्वलोकक्षेमं अयुक्ताभ्यासयोगेन सर्वलोकस्य संभवः नैर्मल्यं नैर्मल्यभावशुद्धिश्च विनाशानं न युज्यते तस्मात् शुद्ध्यर्थं स्नानमादौ विधीयते विकारो धातुवैषम्यं साम्यं प्रवृत्तिरुच्यते सुखसज्ञकम् आरोग्यं विकारो गुणमेव च आदित्यस्य नमस्कारं कुर्वन्ति दिने दिने जन्मन्तरसहस्रेषु दारिद्र्यं नोपजायते क्वचित् धर्म क्वचित् मैत्री क्वचित् अर्थ क्वचित् यश कर्माभ्यास क्वचित् चेति चिकित्सा नास्ति निष्फला यदि बहिर्दोषान् पञ्चदा शोधनं च तत् निरोगमनं काय शिवे कोऽस्त्रविस्मृतिः अजीर्णे भेषजं वारि जीर्णे वारि बलप्रदं भोजने चामृतं वारि भोजनान्ते विषप्रदं चय एव जयद्दोषं कूपितं त्वविरोधय सर्वकोपे बलीयान् संशेषदोषाविरोधः पाचने दीपने स्नेहे तान् श्वेतश्च परिष्कृतान् सर्वदेह विप्रसृत अन्ये दोषे एवाति दुष्टप्राण्यान्मूर्छनात् को द्रव्यस्य विशेषैव वन्द्यतामस्य सम्भवम् दोषायान्ति तथा तेभ्य स्रोतो मुखविशोदय वृद्ध्याभिषन्दनात् पाकात् कोष्ठं वायुश्च निग्रहात् उष्मणोऽल्पबलत्वेन धातुमाद्यं पाचितं दुष्णामाशयगतं रसमामं प्रचक्षते प्रयोगः शमयेत्यादिम् एक अन्यम् उदरे नासो विशुद्धशुद्धस्तु शमयोद्य न कोपयेत् व्यायामादुष्मनैस्तैक्षात् अहिताचरणादपि कोष्ठकाकास्ति मर्माणि द्रुतत्वान् मारुतस्य च पक्वाशयकटी शक्ति शत्रास्ति स्पर्शनेन्द्रियं स्थानं वातस्य तत्रापि पक्वाधानं विशेषतः ओजक्षीयते कोपक्षुद ध्यानशोकश्रमादिः पिबेति दुर्बलोऽभीक्ष्णं ध्यायति व्यततेन्द्रिय दुच्छालो दुर्मनाक्षो भवेच्छामश्च तच्छये स्निग्धं सोमात्मकं शुद्धम् ईशलोहितपीतकं यन्नाशे नियतं नाशो यस्मिन् तिष्ठति सम्यक्त्यादि धातूनाम् अक्षाणां पाटवेन च अनुगृह्णाति विकृतः पित्तं पक्तुष्मदर्शनिनि उरकण्ठशिरक्लोम पर्वाण्यामाशयरसः मेघघ्राणं च जीवा च कपस्य सूतरामुरः नाभिरामाशय स्वेदो लसिकारुधिरं रसः दृगस्पर्शनं च पित्तस्य नाभिरत्र विशेषतः भेषक्षपिते पथ्यम् आहारे भ्रुवनं क्रमात् शालिषष्टिकगोधूममुद्गमांसघृतादिः नित्यं हिताहारविहारसेवीक्षकारी विषयेषु असक्तः दाता समसत्यपरः क्षमावान् आप्तोपसेवी च भवत्यरोगः अनुत्पत्ते समासेन विधिरेष प्रदर्शित निजागन्तु विकाराणाम् उत्पन्नानां च शान्तये शिशिराजाश्रीस्तैषु विद्यायनम् उत्तरम् अदानं च तदा दत्ते नूनां प्रतिदिनं बलम्
अनुरक्त सुचिर्दक्षो बुद्धिमान परिचारक आढ्यरोगी भिषक्वश ज्ञापक सत्ववानती गुरुनामर्थ गुरुनामार्थ सोहित्यं लघूनां नातितृप्तता मात्राप्रमाणं निर्दिष्टं सुखक्रियावत् विजयति शान्तिरामय विकारः अथर्वविहिता शान्तिः प्रतिकूलग्रहाचनं भूत्यागस्पर्शनोपाय निर्दिष्टश्च पृथक् दोषा कदाचित् उत्पन्ति जीतारङ्गनपाचने हेतु संशोधनेषु तान् तेषां पुनरुद्भव शरीरजानां दोषाणां क्रमेण परमौषधं वस्तिगिरेको वह्नं तथा तैलं घृतं मधु मासे द्विसन्ति मागादे क्रमाश्च कृतस्ता शिशिरोऽथः वसन्तश्च ग्रीष्मो वर्षा शरदिमा रोगा सर्वेपि जायन्ते ते गौधिरनधारणे निर्दिष्टं साधनं तत्र भूयिष्ठं हेतु तान् प्रति दोषधातुमला मूलं सदा देहस्य कञ्चल उत्साहश्वासानिश्वासचेष्टा वेगप्रवर्तनिः शुक्रुरुचि प्रभामेधाति शौर्यतनुमादरी श्लेष्मास्तिरत्वसिद्धत्व सन्ति बन्धक्षमादिभिः आमेन तेन सम्पृक्ता दोषा दुष्यश्च दूषिता सामा इत्यपतिष्यन्ते ये च रोगस्तुद्भव ओजक्ष्यते कोपक्षुद ध्यानशोकशमादिभिः